हरिः ओम्। गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिः सीदसादनम्। नो देवी सरस्वती वाजेभिर्वाहिनीपते। श्रीनाममिन्द्रियवतो। वेदादोस्वरक्षोक्तो वेदान्तेजं प्रतिष्ठितः। अस्य प्रकृतिलीनस्य यः परः महेश्वरः। श्रीमहागणाधिपतये नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अग्ने गोभिर्न आगहीन्द्र पुष्ट्यायुधस्वनः। इन्द्रो धत्ता गृहेषु नः। विवायः सहस्रियः स नो गृहेषु धारणते। माऊषा एत्वावसो। ददातु नो रयिमीशा नो जगतस्पतिः। पूर्णेन वावनते। अष्टायो वृषभो वृषासनो गृहेषु धारणते। सहस्रेणायुतेन च। येन देवा अमृतं दीर्घज्ञश्रवो दिव्येन। रायस्पोषत्वमस्मभ्यं गवां कुल्मिं जीवस आयुवस्व। विश्वमनिः सविधातु मेधा स्वाहा। अग्ने गणपतेयस्ते भृद्यो भागस्तेन सह मोदकाक्रममाणाय देहि। ब्रह्मण्ये ब्रह्मन् ब्राह्मणः। ब्रह्मवर्चसी। ब्रह्मवर्चसी जायत। ब्रह्मवर्चसी विब्रह्म वर्चसी। जायतामास्मिन् अस्मिन् राष्ट्रे। राष्ट्रे राजन्यः। राजन्यः। शूरः। शूरो महारथः। भारतो जायत। महारथ इति महारथः। ॐ धेनुः। धेनुर्मोढा। मोढानड्वान्। आयुष्मन्तिः। पुरन्धिः। पुरन्धिर्योषा। योषा जिष्णुः। ज्येष्ठाः। ज्येष्ठाः सभेयः। ज्येष्ठा इति रथेष्ठाः। सभेयो युवा। अस्य यजमानस्य। यजमानस्य वीरः। वीरो जायत। निकामे निकामे। कामे निकामेनः। निकामे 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 निकामे। पर्जन्यः। पर्जन्यो वर्षतो। वर्षतु फलिन्यः। फलिन्यो नः। ओषधयः। ओषधयः पच्यन्ताम्। पच्यन्तां योगक्षेमः। योगक्षेमो नः। योगक्षेम इति योगक्षेमः। कल्पता। इति कल्पता। एष वै मा एष एष वै देवरथो देवरथो मा एष एष वै देवरथः। वै देवरथो देवरथो वै वै देवरथो यद्यद्देवरथो वै वै देवरथो यत्। देवरथो यद्यद्देवरथो देवरथो यद्दर्शवोर्णमासो दर्शवोर्णमासो यद्देवरथो देवरथो यद्दर्शवोर्णमासो। देवरथ इति देवरथः। दर्शवोर्णमासो दर्शवोर्णमासो यद्यद्दर्शवोर्णमासो यो यो दर्शवोर्णमासो यद्यद्दर्शवोर्णमासो यः। दर्शपूर्णमासो यो यो दर्शपूर्णमासो दर्शपूर्णमासो यो दर्शपूर्णमासो दर्शपूर्णमासो यो दर्शपूर्णमासो दर्शपूर्णमासो यो दर्शपूर्णमासो। दर्शपूर्णमासाविदर्शपूर्णमासो। यो दर्शपूर्णमासो दर्शपूर्णमासो यो यो दर्शपूर्णमासा विष्णा दर्शपूर्णमासो यो यो दर्शपूर्णमासा विष्णा। पूर्णमासा विष्णेष्टा दर्शपूर्णमासो दर्शपूर्णमासा विष्णा सोमेन सोमेनेष्टा दर्शपूर्णमासो दर्शपूर्णमासा विष्णा सोमेन। दर्शपूर्णमासा विधिदर्शा पूर्णमासो। विष्णा सोमेन सोमेनेष्टेष्टा सोमेन युजते युजते सोमेनेष्टेष्टा सोमेन युजते। सोमेन यजते यजते सोमेन सोमेन यजते रथस्व। रथस्पष्टे यजते सोमेन सोमेन यजते रथस्पष्टे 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 यजते यजते रथस्पष्ट एवैव रथस्पष्टे यजते यजते रथस्पष्ट एव एवैव रथस्पष्टे रथस्पष्ट एवावसाने वसान एव रथस्पष्टे रथस्पष्ट एवावसाने रथस्पष्ट इति रथस्पष्टे एवावसाने वसान एवैवावसाने वरे वरे वसान एवैवावसाने वरे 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 वसाने वसाने वरे देवानां देवानां वरे वसाने वसाने वरे देवानां वसान इत्यवसाने देवानां देवानां वरे वरे देवानामवाम देवानां वरे वरे देवानामवाम देवानामवाम देवानां देवानामवस्यति स्यत्यव देवानां देवानामवस्यति अवस्यति स्यत्यवावस्यत्येतान्येतानि स्यत्यवावस्यत्येतानि एतान्येतानि स्यति स्यत्येतानि वै वा एतानि स्यति स्यत्येतानि वै एतानि वै वा एतान्येतानि वा अङ्गावलोकस्यङ्गावलोकं शिवा एतान्येतानि वा अङ्गावलोकं शिवा अङ्गापरोगस्यङ्गापरोगं शिवै वा अङ्गापरोगं च संवत्सरस्य संवत्सरस्याङ्गापरोगं शिवै वा अङ्गापरोगं च संवत्सरस्य अङ्गावलोकं संवत्सरस्य संवत्सरस्याङ्गावलोकस्यङ्गावलोकं संवत्सरस्य यद्यत् संवत्सरस्याङ्गावलोकस्यङ्गावलोकं संवत्सरस्य यत् अङ्गापरोगं शीत्यङ्गापरोगं she संवत्सरस्य यद्यत् संवत्सरस्य संवत्सरस्य यद्दर्शपौर्णमासो दर्शपौर्णमासो यत् संवत्सरस्य संवत्सरस्य यद्दर्शपौर्णमासो संवत्सरस्येति संवत्सरस्य यद्दर्शपौर्णमासो दर्शपौर्णमासो यद्यद्दर्शपौर्णमासो यो यो दर्शपौर्णमासो यद्यद्दर्शपौर्णमासो यः दर्शपौर्णमासो यो यो दर्शपौर्णमासो दर्शपौर्णमासो यो एवमेवं यो दर्शपौर्णमासो दर्शपौर्णमासो य एव पूर्णमासो एवमेवं यो य एवं विद्वान् विद्वानेवं यो य एवं विद्वान् विद्वान् विद्वानेवमेवं विद्वान् दर्शपौर्णमासो दर्शपौर्णमासो विद्वानेवमेवं विद्वान् दर्शपौर्णमासो विद्वान् दर्शपौर्णमासो दर्शपौर्णमासो विद्वान् विद्वान् दर्शपौर्णमासो यजते यजते दर्शपौर्णमासो विद्वान् विद्वान् दर्शपौर्णमासो यजते दर्शपौर्णमासो यजते यजते दर्शपौर्णमासो दर्शपौर्णमासो यजते गापरोगस्यङ्गापरोगं यजते दर्शपौर्णमासो दर्शपौर्णमासो यजते गापरोगं दर्शपौर्णमासादिति दर्शा पौर्णमासो यजते गापरोगस्यङ्गापरोगं यजते यजते गापरोगस्यैवैवाङ्गापरोगं यजते यजते गापरोगस्यैव गापरोगस्यैवैवाङ्गापरोगस्यङ्गापरोगस्यैव संवत्सरस्य संवत्सरस्यैवाङ्गापरोगस्यङ्गापरोगस्यैव संवत्सरस्य गापरोगं शीत्यङ्गापरोगं एव संवत्सरस्य संवत्सरस्यैवैव संवत्सरस्य प्रति संवत्सरस्यैवैव संवत्सरस्य प्रति संवत्सरस्य प्रति प्रति संवत्सरस्य संवत्सरस्य प्रति दधाति दधाति प्रति संवत्सरस्य संवत्सरस्य प्रति दधाति संवत्सरस्येति संवत्सरस्य प्रति प्रति दधात्येते एते दधाति प्रति प्रति दधात्येते दधात्येते एते दधाति दधात्येते वै वा एते दधाति दधात्येते वै एते वै वा एते एते वै संवत्सरस्य संवत्सरस्य वा एते एते वै संवत्सरस्य एते एते संवत्सरस्य संवत्सरस्य वै वै संवत्सरस्य चक्षुषी चक्षुषी संवत्सरस्य वै वै संवत्सरस्य चक्षुषी संवत्सरस्य चक्षुषी चक्षुषी संवत्सरस्य संवत्सरस्य चक्षुषी यद्यच्चक्षुषी संवत्सरस्य संवत्सरस्य चक्षुषी संवत्सरस्येति संवत्सरस्य चक्षुषी यद्यच्चक्षुषी चक्षुषी यद्दर्शपौर्णमासो दर्शपौर्णमासो यच्चक्षुषी चक्षुषी यद्दर्शपौर्णमासो चक्षुषी चक्षुषी दर्शपौर्णमासो। यद्यद्दर्शपूर्णमासौ यो यो दर्शपूर्णमासौ यद्यद्दर्शपूर्णमासौ यः मासो यो यो दर्शपूर्णमासो दर्शपूर्णमासो य एवमेव यो दर्शपूर्णमासो दर्शपूर्णमासो य एव दर्शपूर्णमासादिति दर्शपूर्णमासौ एवमेव यो य एवं विद्वान् विद्वानेव यो य एवं विद्वान् एवं विद्वान् दर्शपूर्णमासो दर्शपूर्णमासो विद्वानेवमेवं विद्वान् दर्शपूर्णमासो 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 विद्वान् विद्वान् दर्शपूर्णमासो यजते यजते दर्शपूर्णमासो विद्वान् विद्वान् दर्शपूर्णमासो यजते दर्शपूर्णमासो यजते यजते दर्शपूर्णमासो दर्शपूर्णमासो यजते तां ध्यान यजते दर्शपूर्णमासो दर्शपूर्णमासो यजते तां ध्यान पूर्णमासो यजते तां ध्यान यजते यजते ताभ्यामेवैव ताभ्यां यजते यजते ताभ्यामेव ताभ्यामेव सुवर्गं सुवर्गमेव ताभ्यां ताभ्यामेव सुवर्गम् एव सुवर्गं सुवर्गमेवैव सुवर्गं लोकं लोकं सुवर्गमेवैव सुवर्गं लोकं सुवर्गं लोकं लोकं सुवर्गं सुवर्गं लोकमत्मन लोकं सुवर्गं सुवर्गं लोकमनो सुवर्गमिति सुवः लोकमन्मन लोकं लोकमनु पश्यति पश्यत्यनु लोकं लोकमनु पश्यति पश्यत्यन्मन पश्यत्येषैषा पश्यत्यन्मन पश्यत्येषा पश्यति पश्यत्येषा वै वा एषा पश्यति पश्यत्येषा वै पदधाति तथात्यपो पदधाति तस्मात् तस्मात् तथात्यपो पदधाति तस्मात् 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 तथा तथा तस्मादक्ष्मया क्ष्मया तस्मात् तथा तथा तस्मादक्ष्मया क्ष्मया क्ष्मया तस्मात् तस्मादक्ष्मया पशवः पशवो क्ष्मया तस्मात् तस्मादक्ष्मया पशवः क्ष्मया पशवः पशवो क्ष्मया क्ष्मया पशवोऽङ्गान्यङ्गानि पशवो क्ष्मया क्ष्मया पशवोऽङ्गानि पशवोऽङ्गान्यङ्गानि पशवः पशवोऽङ्गानि पृथक्प्राङ्गानि पशवः पशवोऽङ्गानि प्राङ्गानि प्रहरन्ति हरन्ति प्राङ्गान्यङ्गानि प्रहरन्ति हरन्ति हरन्ति प्रहरन्ति प्रतिष्ठित्यै प्रतिष्ठित्यै हरन्ति प्रहरन्ति प्रतिष्ठित्यै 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 हरन्ति हरन्ति प्रतिष्ठित्यै या या प्रतिष्ठित्यै हरन्ति हरन्ति प्रतिष्ठित्यै या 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 प्रतिष्ठित्यै प्रतिष्ठित्यै या साची साची या प्रतिष्ठित्यै प्रतिष्ठित्यै या साची प्रतिष्ठित्या इति प्रतिष्ठित्यै या साची साची या या साची स्थाभि स्थाभि साची या या साची स्थाभि दक्षिणा दक्षिणाताभिः भरद्वाजो भरद्वाजस्ताभिः दक्षिणा दक्षिणाताभिः भरद्वाजः भरद्वाजो भरद्वाजस्ताभिस्ताभिः भरद्वाजो या या भरद्वाजस्ताभिस्ताभिः भरद्वाजो या भरद्वाजो या या भरद्वाजो भरद्वाजो या प्रदेशे प्रदेशे या भरद्वाजो भरद्वाजो या प्रदेशे या प्रदेशे प्रदेशे या या प्रदेशे स्ताभिस्ताभिः प्रदेशे या या प्रदेशे स्ताभिः स्ताभिस्ताभिः प्रदेशे प्रदेशे स्ताभिः विश्वामित्रो विश्वामित्रस्ताभिः प्रदेशे प्रदेशे स्ताभिः विश्वामित्रः विश्वामित्रो विश्वामित्रो या विश्वामित्रो या या विश्वामित्रस्ताभिस्ताभिर्विश्वामित्रो या विश्वामित्रो या या विश्वामित्रो विश्वामित्रो या उदीची उदीची या विश्वामित्रो विश्वामित्रो या उदीची विश्वामित्रो। विश्वकर्माय एवमेव यो विश्वकर्मा विश्वकर्माय एवं विश्वकर्मेति विश्वकर्मा एवमेव यो एवमेतासामेतासामेव यो एवमेतासा एतासामेतासामेतासामेवमेवमेतासामृद्धिमेतासामेवमेवमेतासामृद्धिम् वेद वेदद्धिमेतासामृद्धिं वेद बन्धुमान् बन्धुमान् भवति यो यो भवति बन्धुमान् बन्धुमान् भवति यः बन्धुमानिति बन्धुमान् भवति यो यो भवति भवति य एवमेव य भवति आसामासायो य आसामेवमेवमासायो य आसामेव आसामेवमेवमासामासामेवं तृप्तिं तृप्तिमेवमासामासामेवं तृप्तिम् एवं तृप्तिं तृप्तिमेवमेवं तृप्तिं वेद वेद तृप्तिमेवमेव तृप्तिं वेद वेद तृप्तिं तृप्तिं वेद कल्पते कल्पते वेद तृप्तिं तृप्तिं वेद कल्पते वेद कल्पते कल्पते वेद वेद कल्पते स्मास्मै कल्पते वेद वेद कल्पते स्मै कल्पते स्मास्मै कल्पते कल्पते स्मै यो यो स्मै कल्पते कल्पते स्मै यः जमदग्निः पुष्टिकामः पुष्टिकामो जमदग्निः जमदग्निः पुष्टिकामस्तदो रात्रेण पुष्टिकामो जमदग्निः जमदग्निः पुष्टिकामस्तदो रात्रेण पुष्टिकामस्तदो रात्रेण ततो रात्रेण पुष्टिकामः पुष्टिकामस्तदो रात्रेण यदुता यदुतो रात्रेण पुष्टिकामः पुष्टिकामस्तदो रात्रेण यदुता पुष्टिकाममिति पुष्टिकामः रात्रेण यदुता यदुतो रात्रेण ततो रात्रेण यजतसो यजततो रात्रेण ततो रात्रेण यजतसः रात्रेण यजतः रात्रेण यजतसो यजता यजतस एतान् एतान् सो यजता यजतस एतान् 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 सस एतान् कोशान् कोशान् एतान् सस एतान् कोशान् एतान् कोशान् कोशागुम् एतान् एतान् कोशागुम् अपुष्यत पश्यत् कोशागुम् एतान् एतान् कोशागुम् अपुष्यते अपुष्यत पश्यत् कोशान् कोशागुम् अपुष्यत् तस्मात् तस्मात् अपुष्यत् कोशान् कोशागुम् अपुष्यत् तस्मात् अपुष्यत् तस्मात् तस्मात् अपुष्यत पश्यत् तस्मात् परितो परितो तस्मात् अपुष्यत पश्यत् तस्मात् परितो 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 तस्मात् तस्मात् परितो जामदग्नियो जामदग्नियो परितो तस्मात् तस्मात् परितो जामदग्नियो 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 परितो परितो जामदग्नियो नन जामदग्नियो परितो परितो जामदग्नियो ना। यावदक्रियौ न जावदक्रियौ जावदक्रियौ न सकं सन्न जावदक्रियौ जावदक्रियौ न सा सन्नन संजानाते जानाते सन्नन संजानाते जानाते जानाते सुखं सञ्जानाते एतामेतां जानाते सुखं सञ्जानाते एतां जानाते एतानेतां जानाते जानाते एतानेवैवेतां जानाते जानाते एतानेव जानाते इति जानाते एतानेवैवैतानेतानेव पोषान् पोषानेवैतानेतानेव पोषान् एव पोषान् पोषानेवैव पोषान् पुष्यति पुष्यति पोषानेवैव पोषान् पुष्यति पोषान् पुष्यति पुष्यति पोषान् पोषान् पुष्यति यो यः पुष्यति पोषान् पोषान् पुष्यति यः पुष्यति यो यः पुष्यति पुष्यति य एवमेव यः पुष्यति पुष्यति य एव एवमेवं यो य एवं विद्वान् विद्वानेवं यो य एवं विद्वान् एवं विद्वान् विद्वानेवमेवं विद्वानिष्यतो रात्रेण ततो रात्रेण विद्वानेवमेवं विद्वानिष्यतो रात्रेण रात्रेण ततो रात्रेण विद्वान् विद्वानिष्यतो रात्रेण यजते यजते ततो रात्रेण विद्वान् विद्वानिष्यतो रात्रेण यजते रात्रेण यजते यजते ततो रात्रेण यजते पुरोडाशिन्यः पुरोडाशिन्यो यजते ततो रात्रेण यजते पुरोडाशिन्यः रात्रेण रात्रेण पुरोडाशिन्यः पुरोडाशिन्यो यजते यजते पुरोडाशिन्य उपसद उपसदः पुरोडाशिन्यो यजते यजते पुरोडाशिन्य उपसदः पुरोडाशिन्य उपसद उपसदः पुरोडाशिन्यः पुरोडाशिन्य उपसदो भवन्ति भवन्ति उपसदः पुरोडाशिन्यः पुरोडाशिन्य उपसदो भवन्ति उपसदो भवन्ति भवन्ति उपसद उपसदो भवन्ति पशवः पशवो भवन्ति उपसद उपसदो भवन्ति पशवः उपसदः भवन्ति पशवः पशवो भवन्ति भवन्ति पशवो वै वै पशवो भवन्ति भवन्ति पशवो वै पशवो वै वै पशवः पशवो वै पुरोडाशः पुरोडाशो वै पशवः पशवो वै पुरोडाशः वै पुरोडाशः पुरोडाशो वै वै पुरोडाशः पशून् पशून् पुरोडाशो वै वै पुरोडाशः पशून् पुरोडाशः पशून् पशून् पुरोडाशः पुरोडाशः पशूनेवैव पशून् पुरोडाशः पुरोडाशः पशूनेव पशूनेवैव पशून् पशूनेवावैव पशून् पशूनेवाव एवावा वै वै वावरुन्धे रुन्धे वै वै वावरुन्धे रुन्धे वावरुन्धे नमन्नगो रुन्धे वावरुन्धे रुन्धे नमन्नगो रुन्धे रुन्धे अन्नं वै वा अन्नगो रुन्धे रुन्धे अन्नं वै अन्नं वै वा अन्नमन्नं वै पुरोडाशः पुरोडाशो वा अन्नमन्नं वै पुरोडाशः वै पुरोडाशः पुरोडाशो वै वै पुरोडाशोऽन्नमन्नं पुरोडाशो वै वै पुरोडाशोऽन्नम् पुरोडाशोऽन्नमन्नं पुरोडाशः पुरोडाशोऽन्नमेवैवान्नं पुरोडाशः पुरोडाशोऽन्नमेव अन्नमेवैवान्नमन्नमेवा वा वैवान्नमन्नमेवा वा एवा वा वै वै वावरुन्धे रुन्धे वै वै वावरुन्धे वरुन्धे रुन्धे वावरुन्धे नादो नादो रुन्धे वावरुन्धे नादः रुन्धे नादो नादो रुन्धे रुन्धे नादः पशुमान् पशुमान् नादो रुन्धे रुन्धे नादः पशुमान् नादः पशुमान् पशुमान् नादो नादः पशुमान् भवति पशुमान् नादो नादः पशुमान् भवति नादरित्यन्नादः पशुमान् भवति भवति पशुमान् पशुमान् भवति यो यो भवति पशुमान् पशुमान् भवति यः पशुमानिति पशुमान् भवति यो यो भवति भवति य एवमेव यो भवति भवति य एव एवमेव यो य एवं विद्वान् विद्वानेव यो य एवं विद्वान् एवं विद्वान् विद्वानेवमेवं विद्वान् रात्रेण ततो रात्रेण विद्वानेवमेवं विद्वान् रात्रेण विद्वानश्वतो रात्रेण ततो रात्रेण विद्वान् विद्वानश्वतो रात्रेण यजते यजते ततो रात्रेण विद्वान् विद्वानश्वतो रात्रेण यजते रात्रेण यजते यजते ततो रात्रेण ततो रात्रेण यजते।